ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। द्वितीय अध्यायस्य तृतीया वल्ली। आदौ प्रथम मंत्रतः एकवारम् उच्चारणं कुर्मः। ऊर्ध्वमूलो वाक्शाख ऊर्ध्वमूलो वाक्शाखा एषोऽश्वत्थः सनातनः एषोऽश्वत्थसनातनः तदेव शुक्रं तद्ब्रह्म तदेव शुक्रं तद्ब्रह्म तदेवामृतमुच्यते तदेवामृतमुच्यते तस्मिन् लोकाश्रिताः सर्वे तस्मिन् लोकाश्रिताः सर्वे तदुनात्येति कश्चन तदुनात्येति कश्चन एतद्वै तत् एतद् यदिदं किञ्च जगत् सर्वम् यदिदं जगत् सर्वं प्राण एजति निःसृतम् प्राणेति निःसृतम् महद्भयं वज्रमुद्यतं एतद्विदुरमृतास्ते भवन्ति महद्भयं वज्रमुद्यतं
महद्भयमुच्यतम् महद्भयमुच्यतं तत्पदी तद्विदुरमृतास्ते भवन्ति एतद्विदुरमृतास्ते भवन्ति भयादस्याग्निस्तपति भयादस्यास्तपति भयात्तपति सूर्यः भयात्तपति सूर्यः भयादिन्द्रश्च वायुश्च भयादिन्द्रश्च मृत्युर्धावति पञ्चमः मृत्युर्धावति पञ्चमः इह चेदशकद्बोद्धुम् इह चेदशकद्बोद्धुम् प्राक्शरीरस्य विस्रसः प्राक्शरीरस्य विश्वसः ततः सर्गेषु लोकेषु लोकेषु शरीरत्वाय कल्पते शरीरत्वाय कल्पते यथादर्शे तथात्मनि यथा स्वप्ने तथा पितृलोके यथा स्वप्ने तथा पितृलोके यथाप्सु परिवददृशे यथा परिदृशे तथा गन्धर्वलोके तथा गन्धर्वलोके छायातपयोरिव ब्रह्मलोके ब्रह्मलोके एवं एतस्यां वल्यां सम्पूर्णं प्रगतिं डेवलप् पश्यामः चेत् अत्र आदौ यमराजमुखेन माता श्रुतिः अस्मान् बोधयति एतत् यत् सम्पूर्णं जगत् ब्रह्माण्डं वर्तते तस्य मूलं कारणं तु अर्थात् मूलं जड़रूपेण यथा वृक्षः भवति वृक्षस्य यथा जड़ इति कल्पना तथैव एतस्य संसार वृक्षस्य मूलं जड़म् इति परमात्मा एव वर्तते परमात्मनः एव तस्मात् परमात्मनः एव संपूर्ण सृष्टेः उत्पत्तिः तस्मिन् परमात्मनि एव स्थितिः पुनः तस्मिन् परमात्मनि एव लयमपि जगतः ब्रह्माण्डस्य इति सूचितम् अर्थात् तस्मिन् लोकाः सृताः तस्मिन् एव एतत् सर्वं वर्तते तदु न अत्येति कश्चन अर्थात् तस्मात् बहिः किमपि नास्ति तस्मिन्नेव अस्ति इति एवं सूचयित्वा पुनः किम् उक्तम् ब्रह्माण्डं वयं पश्यामः अस्माकं पुरतः समक्षमस्ति सूर्यः सूर्यस्य कार्यं चन्द्रः चन्द्रस्य कार्यम् एवं नक्षत्राणि ग्रहाः तेषां सर्वेषां कार्याणि वर्तन्ते पृथ्वी पृथिव्याः अपि कार्यमस्ति एवं एतत् सम्पूर्णं कार्यमित्युक्ते यद्यपि अस्माभिः नानुभूयते तथापि सर्वत्र गतिः वर्तते पृथ्वी अपि धावति निश्चितं पृथिव्याः किञ्चित् यत् स्थानम् अस्ति तस्मिन् स्थाने पृथिवी निरन्तरं गतिं करोति न केवलं पृथ्वी गतिं करोति सूर्यः अपि गतिं करोति चन्द्रमा अपि गतिं करोति सर्वाणि अपि नक्षत्राणि निरन्तरं गत्या एव भवन्ति एवं
पूर्णं ब्रह्मांडं निरन्तरं गतिशीलं वर्तते, सर्वेषां पृथक् पृथक् कार्यं वर्तते। न तावदेव मनुष्याः प्राणिनः जीवाः एतत् यत् किमपि कुर्वन्ति, अर्थात यानि कानि अपि कर्माणि भवन्ति, तेषां कर्मणाम् अनुसारम् एव तेभ्यः फलमपि ईश्वरः विदधाति। सर्वापि व्यवस्था सर्वं सुचारुरूपेण वर्तते। मम कृतं कर्म अन्येभ्यः न गच्छति, अन्येषां कृतानि कर्माणि मम वा अन्येभ्यः न गच्छन्ति। सर्वेषामपि पोस्टल एड्रेस परफेक्ट अस्ति, तत्र एव गच्छति, न अन्यत्र कुत्रापि। भगवतः एतस्मिन् कार्ये कुत्रापि दोषः नास्ति, न कुत्रापि मिस्टेक् वर्तते। एवम् एतत् सम्यक्तया कार्यं प्रचलति। कथं सम्यक्तया प्रचलति? यमराजः वदति, यदि मनुष्यरूपेण प्राणिरूपेण अवगन्तुम् इच्छति तर्हि कथं मनुष्यः कश्चन भृत्यः कश्चन स्वामिनः आदेशं पालयति? किमर्थं पालयति? भयमस्ति, बहुविधं भयमस्ति। अतः भयात् कथं भृत्याः सेवकाः सैनिकाः युद्धं कुर्वन्ति, सर्वेपि कार्यं कुर्वन्ति, तथैव सर्वेपि देवाः अपि तस्मात् एव, अर्थात तस्मात् आदेशं प्राप्य तस्य इच्छानुसारम् इत्यर्थः सर्वे प्रवर्तन्ते। एकस्यापि किंचिदपि प्रमादः अत्र न वर्तते। अहं स्वयमपि इति वक्तुं वदति। भयादग्निस्तपति भयात् तपति सूर्यः, भयादिन्द्रस्य वायुश्च मृत्युः स्वयमहम् अपि। पंचमः अयं, प्रथमः अग्निः, द्वितीयः सूर्यः, इन्द्रः, वायुः, एवं चेत पंचमः अहम्। अहमपि स्वयं निरन्तरं मम कार्ये व्यस्तः अस्मि। यद्यपि मम कार्यं कीदृशमस्ति कस्मै अपि न रोचेत, तादृशं कार्यमस्ति प्राणहरणं, परमहम् ईश्वरस्य इच्छानुसारम् अहमपि एतस्मिन् कार्ये वर्ते इति। एतावदुक्त्वा इदानीं पुनः श्रुतिः वदति, इत्युक्ते सावधानं कुर्वती अस्ति। पश्यतु, इदानीं भवान् यत् शृण्वन्नस्ति, हे नचिकेतः, एतस्य देहस्य त्यागात् पूर्वमेव यदि एतदात्मज्ञानं लभ्यते तर्हि तु कल्याणम्, अर्थात भवतः हितम्। अन्यथा पुनः एतस्मिन् संसारे पूर्वकर्मणाम् अनुसारं कुत्र गतिः भवति, कदा पुनः एषा मतिः प्राप्यते, कदा ईश्वरं प्रति आत्मानं प्रति इच्छा उद्भवेत् इति वक्तुं न शक्यते। अतः यचेदशकद् बोद्धुम्, यदि एतस्मिन् जन्मनि एव बोद्धुम् अशकत्, अर्थात शक्नोति, तर्हि तु बहु उत्तमम् अस्ति। एतद् उक्त्वा अनन्तरं पुनः किं वदति? एतद् यद् अहं वदन्नस्मि एतस्मिन्नेव लोके देहे, तस्य भावः कः इत्युक्ते आत्मज्ञानं केवलं स्थानद्वये एव सम्भवति। एकम् एतस्मिन् मर्त्यलोके, द्वितीयं ब्रह्मलोके। अन्ये ये लोकाः सन्ति तेषु लोकेषु आत्मज्ञानं न संभवति, यतो हि तत्र स्पष्टतया आत्मबोधः अपि न संभवति। परं स्वर्गलोकस्य इत्युक्ते ब्रह्मलोकस्य प्राप्तिः कथमस्ति? सहजा नास्ति, सहजतया न प्राप्यते। तादृश बहूनि पुण्यकर्माणि अपेक्षितानि भवन्ति। पुनः तत् कदा प्राप्यते? तत्प्राप्यपि कदा मुक्तिः इत्युक्ते ब्रह्मणा सह सृष्टेः आन्तं तत्र स्थातव्यं भवेत्। तदपेक्षया सर्वोत्तमं किमस्ति? अयं लोकः, मर्त्यलोकः। एतस्मिन् लोके इदानीं
एषः यः देहः प्राप्तः अस्ति एतस्मिन् देहे एव, अतः यथादर्शे तथात्मनि इति उक्तं स्पष्टतया रूपम् अवबोद्धुं शक्नोति। एतावदुक्तम्, एतावता उक्त्वा अनन्तरं पुनः एतद् यद् इन्द्रियादिकमस्ति सम्पूर्णम्, इन्द्रियादिकम् इत्युक्ते पंच ज्ञानेन्द्रियाणि, पंच कर्मेन्द्रियाणि, पंच प्राणाः, मनः, बुद्धिः, चित्तम्, अहङ्काराः इति इन्द्रियादिकम्। इत्युक्ते सर्वाणि करणानि, बाह्यकरणानि, अन्तःकरणानि इति सर्वं मिलयित्वा अर्थात् लिङ्गशरीरम्, लिङ्गदेहः, सूक्ष्मशरीरमिति। एतद् यत् सूक्ष्मशरीरमस्ति तस्य सूक्ष्मशरीरस्य स्कैनिंग कर्तुं वदति। स्कैन करोतु, अथवा अपरभाषायां वदामश्चेत् एतस्य लिङ्गदेहस्य बायोडेटा अस्माभिः प्राप्तव्यम्। यदि बायोडेटा प्राप्ता तर्हि तदनुसारं तेन सह व्यवहारः सम्भवेत्। अन्यथा अन्यथा तादात्म्यं भवति। अतः तादात्म्यं यदस्ति तन्न भवेत्, अथवा तादात्म्यं यदस्ति तत् निर्गच्छेत्। तदर्थम् अनात्मनः संपूर्ण स्वभावः ज्ञातव्यः। तत् किम् इति, अतः तस्मिन् विषये इदानीम् अग्रिममन्त्रस्य प्रारम्भः भवति। इत्युक्ते आत्मज्ञानस्य प्राप्तिः केन प्रकारेण भविष्यति, तथा च तेन ज्ञानेन अर्थात आत्मज्ञानेन ज्ञान प्राप्ति द्वारा किं प्रयोजनं सिद्ध्यति इति अग्रिम मंत्र द्वारा उच्यते। भाष्ये संगति अस्ति, एकं वाक्यम् अस्ति, पठामः। कथमसौ बोद्धव्यः कथमसौ बोद्धव्यः किं वा तदवबोधे प्रयोजनम् किं वा तदवबोधे प्रयोजनम् इत्युच्यते। इत्युच्यते। कथम असौ बोद्धव्यः, असौ इत्युक्ते असौ आत्मा, प्रकरणे अयम् एषः यः विषयः प्रकरणस्थः आत्मा, असौ आत्मा कथं बोद्धव्यः, केन प्रकारेण ज्ञातव्यः, ज्ञानं कथं भवेत्। किं वा तदवबोधे प्रयोजनम्, तस्य अवबोधे ज्ञाने प्रयोजनं किमस्ति इति उच्यते इति मंत्रद्वारा सूचयति श्रुतिः अथवा यमराजः अथवा यमराजमुखेन श्रुतिः। मंत्रं पठामः। इन्द्रियाणां पृथक् भावम् इन्द्रियाणां पृथग्भावम् उदयास्तमयौ च यत् उदयास्तमयौ च यत् पृथगुत्पद्यमानानाम् पृथगुत्पद्यमानानाम् मत्वा धीरो न शोचति। मत्वा धीरो न शोचति। इन्द्रियाणां पृथग्भावम् उदयास्तमयौ च यत् पृथगुत्पद्यमानानाम् धीरो न शोचति। इंद्रियाणां पृथक् भावम् उदयास्तमयौ च यत् पृथक् उत्पद्यमानानां मत्वा धीरः न शोचति। पृथक् उत्पद्यमानानां इंद्रियाणां यत् पृथक् भावम्,
उदयास्तमयौ च मत्वा धीरः न शोचति इति अन्वयक्रमः अस्ति। पृथक् उत्पद्यमानानाम् इन्द्रियाणां, पृथक् उत्पद्यमानानाम् इत्युक्ते पृथक्त्वेन जायमानानां, पृथक् उत्पद्यमानानाम् इन्द्रियाणाम् अर्थात् श्रोत्रादीनां, श्रोत्रादि इन्द्रियाणि सन्ति, ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि उभयमपि। यत् पृथक् भावम्, यत् पृथक् भावम्, पृथक् भावम् इत्युक्ते पृथक्त्वं, भिन्नता, सर्वेषां भिन्नता अस्ति, अर्थात् सर्वेषां कार्यभेदः अस्ति इति। उदयास्तमयौ च सर्वेषाम् इन्द्रियाणाम् उत्पत्तिः। अस्तमयत्वम् इत्युक्ते लयं प्राप्नुवन्ति, उत्पत्तिश्च लयश्च इति। न केवलम् इन्द्रियाणाम्, इन्द्रियाणां ये विषयाः सन्ति ते अपि अत्र ग्रहीतव्याः। अतः उदयास्तमयौ च अर्थात् उत्पत्ति प्रलयौ च इत्यर्थः। मत्वा इत्युक्ते ज्ञात्वा, विज्ञाय, धीरः अर्थात् विवेकी, न शोचति, न शोचति अर्थात् शोकरहितः भवति इत्यर्थः। भाष्यं पश्यामः। इन्द्रियाणां श्रोत्रादीनां इन्द्रियाणां श्रोत्रादीनां स्वस्वविषयग्रहण प्रयोजनेन स्वस्वविषयग्रहणप्रयोजनेन स्वकारणेभ्यः आकाशादिभ्यः स्वकारणेभ्यः आकाशादिभ्यः पृथक् उत्पद्यमानानां पृथक्त्वमानानाम् अत्यन्तविशुद्धात् अत्यन्तविशुद्धात् केवलात् चिन्मात्रात्मस्वरूपात् पृथक् भावम् स्वभाव विलक्षणतात्मकताम् तथा तेषाम् एव इन्द्रियाणाम् उदयास्तमयौ च उत्पत्ति प्रलयौ जाग्रत् स्वापावस्थापेक्षया न आत्मनः इति मत्वा ज्ञात्वा विवेकतः धीरः धीमान् न शोचति। आत्मनः नित्यैकस्वभावस्य अव्यभिचारात् शोककारणत्वानुपपत्तेः तथा च तरति शोकमात्मवित् इति। इन्द्रियाणाम्, इन्द्रियाणाम् अर्थात् श्रोत्रादीनां, श्रोत्रादीनाम् इति कथनेन श्रोत्रं, त्वक्, चक्षुः, रसना, अनन्तरं किम्? घ्राणम् इति। एतानि इन्द्रियाणि कानि? ज्ञानेन्द्रियाणि, पुनः कर्मेन्द्रियाणि अपि। अर्थात् कानि कर्मेन्द्रियाणि? वाक्पाणिपाद वायुपस्थ
वाक् पाणिपाद पायुपस्थादीनि एतानि कर्मेन्द्रियाणि। एतेषाम् इंद्रियाणाम् अर्थात श्रोत्रादीनां स्वस्व विषय ग्रहण प्रयोजनेन अत्र एतानि सर्वाणि इंद्रियाणि स्वस्व विषयानि गृह्णन्ति खलु। अस्माभिः एकवारं पूर्वं पठितं किञ्चित् विचारणीयम्। एतानि इंद्रियाणि इत्युक्ते व्यवहारार्थम् अस्माकं बहूनि साधनानि सन्ति। स्थूल देहतः आरभ्य सूक्ष्म देह पर्यन्तम् एतत् संपूर्णं साधनमेव अस्ति। अतः कार्यकरण संघातम् इति उच्यते। यत्र कार्यकरण समूह रूपेण एतानि सर्वाणि करणानि सन्ति, साधनानि सन्ति। अतः व्यवहारार्थम् एतानि सर्वाणि अस्माकं साधनानि इति उच्यन्ते। तदेव करणम् इति उच्यते। बाह्यकरणम् इन्द्रियाणां कृते उच्यते। शब्दादि पंच विषयाणां ज्ञानार्थं पंच ज्ञानेन्द्रियाणि सन्ति, श्रोत्रादीनि। तथैव आदान गमनादि क्रियार्थं पंच कर्मेन्द्रियाणि सन्ति। एतैः करणैः विषयाः अवगम्यन्ते। अवगम्यन्ते इत्युक्ते विषयाणां बोधः, विषयेन अस्माकं कः लाभः, तेन अहं किं प्राप्स्यामि इत्यादि बोधः ज्ञानेन्द्रियद्वारा, अथवा विषये विषयं प्राप्य भोगानन्तरं तस्य स्वादग्रहणं तदपि अस्ति बोधः ज्ञानम्। एतत् सर्वं ज्ञानेन्द्रियद्वारा। तो विषयः यदा श्रोत्रेन्द्रियद्वारा ज्ञातः तदा हस्तेन्द्रियद्वारा, पादेन्द्रियद्वारा, गमनद्वारा, ग्रहणद्वारा इत्यादि कर्मेन्द्रियैः विषयाः प्राप्यन्ते। अतः इन्द्रियाणि विषयाः च उभयमपि अत्र सम्बन्धं पश्यामः। एवं चेत् एतैः सर्वैः करणैः विषयाः अवगम्यन्ते, कार्याणि च सम्पाद्यन्ते। विषयाणाम् अवगमनं, कार्याणां सम्पादनम् उभयमपि। अस्माकम् एकम् अन्तःकरणमपि वर्तते खलु। कार्यवृत्तिभेदात् चतुर्धा वृत्तयः सन्ति अन्तःकरणस्य। संकल्प विकल्प रूपेण काचित् एका वृत्तिः अस्ति, सा मनोवृत्तिः इति उच्यते। निश्चय रूपेण निश्चयात्मिका एका वृत्तिः अस्ति, सा वृत्तिः बुद्धिवृत्तिरिति उच्यते। अतः मनः, बुद्धिः एवमेव चित्तं स्मरणात्मकं यदस्ति तच्चित्तम्। एवमेव अहं वृत्तिः अहंकारः इति। अतः मन बुद्धि चित्तम् अहंकारः। एवं इत्युक्ते चतुर्धा कार्य दृष्ट्या, कार्य प्रकार दृष्ट्या संकल्प विकल्पादित्वेन अर्थात संकल्प विकल्पत्वेन निश्चयात्मिका, स्मरणात्मिका, अहंकारत्वेन च एवं कार्यमधिकृत्य मन बुद्धि चित्ताहंकार वृत्तयः इति उच्यन्ते। तद अंतःकरणमिति। एतेषां समस्तानां अर्थात समस्त करणानां स्व स्व कारणेभ्यः। एतेषां कारणं किम्? एकैकम् इन्द्रियं पश्यामः चेत् चक्षुरिन्द्रियं। चक्षुरिन्द्रियस्य कार्यं किम्? अर्थात चक्षुरिन्द्रियं कार्यम्। चक्षुरिन्द्रियस्य कारणं किम्? यस्य उत्पत्तिः भवति तत् कार्यत्वेन उच्यते।
यस्मात् उत्पत्ति भवति तत्कारणत्वेन उच्यते। चक्षुरिन्द्रियस्य उत्पत्तिः कस्माद् अभवत्? अग्नि स्मरणे अस्ति? अग्निः अग्नि अग्निरिति अस्तु। अग्निः इति इत्युक्ते पंचभूतेषु एकं महाभूतं खलु। पंचमहाभूतेषु एकं महाभूतम् अग्निः इति। अग्निः इति यत् महाभूतं तस्मिन्नपि त्रयः गुणाः सन्ति। सत्त्वरजस्तमादिभेदेन त्रयः गुणाः सन्ति। त्रिषु गुणेषु त्रयाणामपि पृथक् पृथक् कार्यं वर्तते। सत्वगुण कार्यं पृथक्, रजोगुण कार्यं पृथक्, तमोगुण कार्यं पृथक्। चक्षुरिन्द्रियमिति ज्ञानेन्द्रियम्, एतस्य ज्ञानेन्द्रियस्य अग्निरिति एतद्यद्भूतं महाभूतेषु एकं महाभूतं, तस्मिन् त्रयः गुणाः। त्रिषु कस्य गुणस्य कार्यम् एतत्? स्मरणे अस्ति? तत्त्वबोधः स्मर्यते? वस्तुग्रहणं न, कस्य गुणस्य कार्यम् एतदिन्द्रियम्? कस्मात् गुणात्? अग्नेः कस्मात् गुणात्? त्रयः गुणाः सन्ति। रजोगुणात् चक्षुरिन्द्रियमिति ज्ञानेन्द्रियं खलु। सर्वाणि अपि ज्ञानेन्द्रियाणि सत्वगुण सर्वाणि अपि ज्ञानेन्द्रियाणि सत्वगुणकार्याणि सन्ति। आकाशः अस्ति, आकाशस्य सत्वगुणात् श्रोत्रेन्द्रियम् उत्पन्नं खलु। आकाशस्य सत्वांशात् श्रोत्रेन्द्रियम् उत्पन्नं। तथैव वायोः सत्वांशात् त्वगिन्द्रियम् उत्पन्नं। तथैव अग्नेः सत्वांशात् चक्षुरिन्द्रियम्। तद्वत् एव जलस्य सत्वांशात् रसनेन्द्रियम्। तथैव पृथिव्याः सत्वांशात् घ्राणेन्द्रियम्। एतानि पंच ज्ञानेन्द्रियाणि पंचमहाभूतेभ्यः पृथक् पृथक् महाभूतेभ्यः तेभ्यः अपि सत्वगुणेभ्यः पृथक् पृथक् सत्वगुणेभ्यः एकस्य महाभूतस्य एकस्मात् सत्वगुणात्, न तु सर्वेषाम्। एकैकम् इन्द्रियम् उत्पन्नम् इति स्पष्टं खलु। तथैव कर्मेन्द्रियाणि अपि वाक् पाणिपादपायुपस्थादीनि एतानि अपि आकाशादारभ्य पृथ्वी इति एतानि यानि पंचमहाभूतानि सन्ति तेभ्यः पंचमहाभूतेभ्यः पंचमहाभूतानां रजोगुणेभ्यः पृथक् पृथक् रजोगुणेभ्यः एतानि पंच कर्मेन्द्रियाणि अपि उद्भूतानि सन्ति। स्पष्टं खलु। इदानीं पंच ज्ञानेन्द्रियाणि पंच कर्मेन्द्रियाणि अभवन्। शिष्टं किं? पंच प्राणाः। एते पंच प्राणाः पंचमहाभूतानि एतानि यानि तेभ्यः समष्टि रजोगुणेभ्यः पंच प्राणाः उत्पन्नाः। एवमेव मनः बुद्धि चित्तम् अहंकारः इति एतद् यत् अन्तःकरणमस्ति एतत् सर्वम् उपरि उक्तं सर्वं बाह्यकरणम् अभवत्। ज्ञानेन्द्रियाणां कार्यं बाह्यविषयान् अधिकृत्य, कर्मेन्द्रियाणां कार्यमपि बाह्यविषयान् अधिकृत्य, अतः बाह्यकरणम् इति उच्यते। अन्तःकरणानि
मन बुद्धि चित्तम अहंकारः इति अंतःकरणानि सन्ति। अतः अंतःकरणानि एतानि सर्वाणि अपि सर्वेषामपि पंचभूतानां समष्टि कार्यमस्ति। अर्थात सम्मिलितांशेभ्यः कः अंशः पुनः सत्वांश सम्मिलित सत्वांशेभ्यः अंतःकरणम् उद्भूतम् कार्यभेदात् मन बुद्धि चित्तम अहंकारः इति एवं पृथक पृथक उच्यते। एतेषां सर्वेषाम् अर्थात एतानि सर्वाणि कार्याणि यतो हि उत्पन्नानि एतेषां सर्वेषां कारणं पंचमहाभूतानि। स्पष्टं कस्य कः माता पिता इति डीएनए प्राप्तं तदेव ज्ञातव्यमस्ति। एवं एतेभ्यः एतानि सर्वाणि इन्द्रियादीनि सर्वाणि उत्पन्नानि सन्ति। इत्युक्ते यथा सत्वंश कार्यं तथा रजोंश कार्यमपि। विचारणीयः अंशः इत्युक्ते उत्पद्यन्ते तस्मात् कार्याणि सन्ति यतो हि तेषाम् एकम् अस्तित्वं प्राप्तम् अतः कार्याणि इति। येषाम् उत्पत्तिः तेषां विनाशः अपि भवति। जातस्य हि ध्रुवो मृत्युः विनाशः अपि भवति। अतः उत्पत्ति विनाशः एतद्द्वयमपि पश्यामः चेत् नित्यं वा अनित्यं वा अनित्यमेव। तेन तस्य कार्यस्य अनित्यता सिद्धा अभवत्। एतत् अनित्यम् इति। इत्युक्ते सर्वाणि इन्द्रियाणि मनः बुद्धि चित्तम् अहंकारः इति अंतःकरणानि अपि एतेषां सर्वेषाम् उत्पत्तिः वर्तते अतः विनाशः अपि वर्तते एव। एतत् सर्वं कार्यमिति अनित्यम् इति सिद्धमभवत्। इत्युक्ते उत्पन्नं तस्मात् कार्यं विनाश उत्पन्नं तस्मात् विनाशः अपि अतः अनित्यता इति सिद्धम्। इदानीम् एतेषां सर्वः व्यवहारः अस्ति। चक्षुरिन्द्रियस्य व्यवहारः तं व्यवहारम् अहं भवान् भवति जानीमः खलु। इदानीं दृग्दृश्य विवेकस्य स्मरणं करणीयम्। रूपं दृश्यं लोचनं दृक् तद्दृश्यं दृक्तुमानसं दृश्याः धीवृत्तयः साक्षी तु अहमेव। साक्षी दृगेव तदेव दृष्टा दृग्। स्पष्टम्। एवं पश्यामः चेत् एतेषाम् इन्द्रियाणाम् इन्द्रियाणि किं कुर्वन्ति किम् आनयन्ति किं पश्यन्ति एतैः किम् अवगम्यते सर्वमपि एतदेव उच्यते। इन्द्रियाणां क्रियाकलापः एव इन्द्रियाणां व्यवहारः। अतः इन्द्रियाणां सर्वेषाम् एतेषाम् इत्युक्ते सर्वेषाम् अंतःकरणानां बाह्यकरणानाम् इत्युक्ते सूक्ष्म देहस्य संपूर्णस्य अथवा कार्यकरण संघातस्य इति क्रोडीकृत्य पदप्रयोगः। एतेषां सर्वेषां व्यवहाराणाम् अहं ज्ञाता अस्मि अहं द्रष्टा अस्मि। अतः दृश्यं मत्तः पृथक् अभवत् अहं दृष्टा तेभ्यः पृथक् अभवम् इति स्पष्टम्। व्यवहार समये जाग्रद अवस्थायां अत्र भाष्ये अस्ति खलु स्वस्व विषय ग्रहण प्रयोजनेन अर्थात् स्वस्व विषय ग्रहणम् अस्ति तस्मात् स्वकारणेभ्यः आकाशादिभ्यः पृथक् उत्पद्यमानानाम् एतानि सर्वाणि इन्द्रियाणि आकाशादि पंचमहाभूतेभ्यः
पृथक् पृथक् महाभूतेभ्यः एतानि सर्वाणि उत्पन्नानि यतो हि सर्वेषां पृथक् पृथक् कार्यमस्ति। चक्षुरिन्द्रियं स्वादं गृह्णातुं न शक्नोति, अतः रसनेन्द्रियस्य कार्यं चक्षुरिन्द्रिय द्वारा न सेत्स्यति। त्वगिन्द्रियस्य कार्यं चक्षुरिन्द्रिय द्वारा न सेत्स्यति, अथवा त्वगिन्द्रिय द्वारा चक्षुरिन्द्रियस्य कार्यं न सेत्स्यति। अतः सर्वेषां पृथक् पृथक् कार्यमस्ति। तो स्व स्व विषय ग्रहण प्रयोजनेन एतानि सर्वाणि इन्द्रियाणि सर्वेषाम् एतेषां निश्चितः कश्चन विषयः अस्ति तदेव ग्रहीतुं शक्नुवन्ति, न तु एकमेव इन्द्रियं सर्वान् विषयान् ग्रहीतुं शक्नोति। अतः तस्मात् तद्ग्रहण प्रयोजनेन स्वकारणेभ्यः एतेषां सर्वेषाम् इन्द्रियाणां कारणानि सन्ति। कानि? आकाशादि पंचमहाभूतानि, तेभ्यः आकाशादिभ्यः पृथक् उत्पद्यमानानाम्, अर्थात पृथक् पृथक् एतेषाम् उत्पत्ति अस्ति। पुनः अहं कीदृशः? अत्यंत विशुद्धात्म केवलात् चिन्मात्रात् स्वरूपात् पृथक् भावम् एतेषाम्। इदानीम् अहम् एतेभ्यः सम्पूर्णतः पृथक् अस्मि। एतेषाम् अनित्यता अस्ति इत्युक्ते जागृत व्यवहाराः यदा भवन्ति, स्वप्न व्यवहाराः यदा भवन्ति, द्वयोः व्यवहारयोः मध्ये भेदः अस्ति। परन्तु जाग्रत व्यवहारस्य द्रष्टा ज्ञाता अहं, स्वप्न व्यवहारस्य द्रष्टा ज्ञाता अहं, मयि भेदः नास्ति। स्वप्न व्यवहारः जाग्रत अवस्थायां स्वप्न विषयाः कार्याय न भवन्ति, जाग्रत विषयाः स्वप्न जगति कार्याय न भवन्ति, परन्तु अहं जाग्रत कार्याय अस्मि, स्वप्न काले अपि कार्याय अस्मि। मयि भेदः नास्ति, तेषु भेदः अस्ति, तयोः मध्ये भेदः अस्ति। अतः न तावदेव सुषुप्तौ यदा इन्द्रियाणि सर्वाणि लयं प्राप्नुवन्ति, कदाचित् प्रश्नः भवति, जाग्रत अवस्थायां चक्षुः उद्घाटितमस्ति, दृश्यं प्राप्यते, जाग्रत अवस्थायां मनः अस्ति, बोधः भवति, बुद्धिः अस्ति, निर्णयः भवति। सुषुप्तौ चक्षुः नास्ति, चक्षुः नास्ति तर्हि दृश्यं न भविष्यति। यतो हि दृश्यं प्राप्तुं चक्षुरिन्द्रियस्य अपूर्वता अस्ति। अतः चक्षुः तत्र नास्ति, लयं प्राप्नोति, तस्मात् दृश्याणि न सन्ति इति नास्ति। यदा वयं सुषुप्तौ भवामः तदा किं बहिः पशवः न भवन्ति, अथवा मार्गे वाहनानां गमनागमनं न भवति, उत अमेरिकायां हिमवृष्टिः न भवति, रात्रौ किमपि कार्यं न भवति इति अस्ति वा? कार्याणि भवन्ति, परन्तु तानि कार्याणि द्रष्टुं मम चक्षुः तस्मिन् समये कार्ये नास्ति, यतो हि चक्षुरिन्द्रियं लयं प्राप्नोत्। एतस्मात् कारणात् अतः तस्मिन् कार्ये तस्मिन् समये रूपं न प्राप्यते, यतो हि चक्षुरिन्द्रियस्य अस्ति, नास्ति इति न, परन्तु चक्षुरिन्द्रियं द्रष्टुं शक्नोति उत न शक्नोति। यथा जाग्रत अवस्थायां सर्वं दृष्टम् इति अहं जानामि, तथैव सुषुप्त्यवस्थायां किमपि न दृष्टम् इत्यपि अहं जानामि। परन्तु अहं जानामि इति वक्तुम् इन्द्रियाणाम् आवश्यकता भवति, इन्द्रियाणि तस्मिन् समये न सन्ति, अतः अहं कं वदामि? अहं पाठयितुम् इच्छामि, भवन्तः न सन्ति चेत् अहं कं पाठयामि? पाठयितुं भवताम् उपस्थितिः आवश्यकी, तथैव श्रावयितुं कश्चन श्रोता आवश्यकः। न केऽपि सन्ति, न किमपि नास्ति, कुत्र वक्तव्यम्?
अतः अहं जानामि परन्तु अहं मौनेनैव तिष्ठामि, मम कार्यं नास्ति। जागरणानन्तरम् अहं वदामि किं, यथा थियेटर् मध्ये फलके यदा चित्राणि आगच्छन्ति तदा सर्वं चित्रं दृश्यते, यदा चित्राणि न सन्ति तदा चित्राणि न दृश्यन्ते। इत्युक्ते अस्ति चेत् दृश्यते, नास्ति चेत् न दृश्यते, उभयमपि दृश्यते। नास्ति इत्यपि दृश्यते, अस्ति इत्यपि दृश्यते, उभयमपि दृश्यते। तथैव जाग्रत व्यवहाराः स्वप्न व्यवहाराः तत्र तानि दृश्यानि सर्वाणि सन्ति तस्मात् गृह्यन्ते। सुषुप्तौ तेषां व्यवहारः नास्ति, न मनसः व्यवहारः अस्ति, न इन्द्रियाणां व्यवहारः अस्ति, दृश्यानि न गृह्यन्ते। अतः दृश्यानि तत्र चित्तपटवत् चित्रे किमपि पटे किमपि चित्रं नास्ति, तस्मात् न गृह्यते इति। परन्तु पटः तु गृह्यते, इत्युक्ते तस्मिन् समये गृहीता तु वर्तते। तथैव सुषुप्तौ अपि अहं सर्वं पश्यन्नस्मि, किमपि नास्ति इति पश्यामि। अतः जागरणानन्तरम् अहं सुखेन अस्वाप्सम्, न किमपि मया तत्र दृष्टम्। इत्युक्ते यदा पश्यामः तदेव विक्षेपः अस्ति, तस्मिन् समये विक्षेपः किञ्चिन् मात्रमपि नासीत् इति सिद्धं भवति। अतः सर्वव्यवहाराणाम् अहं ज्ञाता अस्मि। सुषुप्तौ एतेषां लयसमये, इन्द्रियादीनां लयसमये अपि एतेषाम् इन्द्रियादि व्यवहाराणां चित्रादीनां रसादीनां गन्धादीनां सर्वेषामपि अभावः अस्ति। अतः अभावानामपि अहं ज्ञाता अस्मि। यदा अस्ति चेत् तस्य ज्ञाता, नास्ति चेत् तस्यापि ज्ञाता अहमेव अस्मि इति पश्यामः चेत् अतः अस्माभिः उच्यते नाहम् इन्द्रियाणि, नाहं मनः, नाहं बुद्धिः इति वक्तुं शक्नुमः। एतत् स्पष्टं ज्ञातं चेत् एवम् अहम् आत्मा एतेभ्यः सर्वथा विलक्षणः। एवम् इन्द्रियाणां पृथक् भावं मत्वा, अतः शुद्धात्म केवलात् चिन्मात्रात् स्वरूपात् मम स्वरूपतया अहं कथं शुद्धात्मा विशुद्धात्मा केवलः चिन्मात्रः इति मम स्वरूपमस्ति। अतः एतस्मात् स्वरूपात् पृथक् भावम् इत्युक्ते अहं नित्यः, तस्मात् पृथक् तत् सर्वम् अनित्यम् इति स्पष्टम् अभवत्। इन्द्रियाणां पृथक् भावं मत्वा, पृथक् भावम् इत्युक्ते स्वभाव विलक्षणात्मकताम्। स्वभावे विलक्षणता अस्ति। आत्मनः स्वभावः नित्यः शुद्धः चिन्मात्रः एकः अद्वयः। अनात्मनः स्वभावः विनाशी अनित्यः, न एकः अनेकः इति सर्वं विपरीतम्। उत्पत्तिः जन्म विनाशः सर्वमपि अनात्मनः स्वभावः अस्ति। अतः एवं ज्ञातम्। एवमेव अस्माभिः विवेकः करणीयः भवति। इन्द्रियाणि अनित्यानि जडानि दृश्यानि, अहं नित्यः चेतनः द्रष्टा इति तद् विचार्यताम्। जाग्रत अवस्थायाम् इन्द्रियाणि अन्तःकरणं च सर्वं कार्ये भवन्ति। स्वप्ने इन्द्रियादीनि लयं प्राप्नुवन्ति, परन्तु मनः तत्र भवति, अन्तःकरणं भवति। अतः अन्तःकरणं क्रियाशीलं तिष्ठति, तस्मात् तेषां व्यवहारः अपि अवबुध्यते। परं सुषुप्तौ अन्तःकरणमपि लयं प्राप्नोति, क्रियाशीलं न भवति। परमहं जागृतौ सर्वव्यवहारान् यथा पश्यामि, सुषुप्तौ केवलम् अन्तःकरणं यच्च
दृश्याकारेण भवति तदपि प्रकाशयामि। सुषुप्तौ च सर्वेषाम् अभावं च प्रकाश। स्वप्ने स्वप्ने केवलम् अंतःकरणं यत्र दृश्यरूपेण अस्ति, दृश्यरूपेण अस्ति अर्थात् मनः एव सर्वदृश्यरूपेण अस्ति। मनः एव पृथक् पृथक् रूपं तत्र नाना रूपं प्राप्नोति। अतः अंतःकरणमेव तत्र दृश्यरूपेण वर्तते। तेषां सर्वेषां दृश्यानाम् अहं द्रष्टा तत्र स्वप्नकाले। तथैव सुषुप्तिकाले किमस्ति? सुषुप्तिकाले सर्वेषामपि अभावः अस्ति। अतः सुषुप्तौ सर्वेषाम् अभावम् अहं प्रकाशयामि। अतः एतेभ्यः अहं पृथक् एव अस्मि। दर्शनं, स्पर्शनं, घ्राणं यथा ज्ञानेन्द्रिय विषयाः, गमनागमनादिकं कर्मेन्द्रिय विषयाः किमपि मयि नास्ति इति सिद्धं भवति। एते सर्वेपि करणानां धर्माः सन्ति इति सिद्धं भवति। एतानि करणानि एतेषां धर्माः च ईदृशाः सन्ति, उदयास्तमयाः सन्ति। एतेषाम् उत्पत्तिः अस्ति, एतेषां लयः अपि वर्तते। परमहं सच्चिदानंद स्वरूपः नित्यः अव्यभिचारी इति। अवस्थाः आगमापायिनः सन्ति। सुषुप्त्यवस्था, जागृत अवस्था, स्वप्नावस्था, एतत् सर्वं गच्छति आगच्छति। अहं नित्यः चिदैक घनरसः तस्मात् अहम् अवस्थाभ्यः पृथक् अस्मि। एवं कार्यकरण संघातेभ्यः त्रिभ्यः अवस्थाभ्यः च विविच्य स्वीये नित्य प्रकाश रूपे आत्मस्वरूपे स्थितिः इति यदा भवति तदा सः एव धीरः इति। पश्यतु इदानीं भाष्यम्। एवं एतेभ्यः अर्थात् स्वकारणेभ्यः आकाशादिभ्यः पृथगुत्पद्यमानानाम् इंद्रियाणां श्रोत्रादीनाम् एतेभ्यः सर्वेभ्यः अर्थात् एतत् सर्वं पृथक् इति। एतेभ्यः अत्यंत विशुद्ध केवल चिन्मात्र स्वरूपात् पृथक् भावम् अर्थात् स्वभाव विलक्षणात्मकताम् तथा तेषामेव इंद्रियाणाम् उदयास्तमयौ च। उदयास्तमयौ इत्युक्ते उत्पत्ति प्रलयौ, उत्पत्तिश्च प्रलयश्च, उदयः च अस्तमयः च इति। जाग्रत स्वापावस्थापेक्षया अर्थात् एतेषां सर्वेषाम् एतद् यद् अवस्थात्रयमस्ति तदपेक्षया न आत्मनः अर्थात् एतत् सर्वं कस्य आत्मनः वा नैव। आत्मनः एताः अवस्थाः एतत् सर्वं न किमपि वर्तते इति मत्वा इति ज्ञात्वा एवं सम्यक् विविच्य विवेचनं कृतं चेत् विवेकतः अहं भवान् भवति अयं कः इति उच्यते। श्रुतिः वदति धीरः, धीमान्, विवेकी। एवं चेत् पुनः कस्मात् शोकं प्राप्नोति, कुत्र दुःखं प्राप्नोति? दुःखस्य शोकस्य किमपि कारणं नास्ति। यतोहि सुख दुःखादयः एते सर्वेपि धर्माः तेषां विषयाणां। मम धर्मः सुख धर्मः इति न, अहं तु स्वरूपतः एव सुख स्वरूपः अस्मि, आनंद स्वरूपः अस्मि। स्वरूपः इति धर्मः न उच्यते, स्वरूपः इति मूलं तदेव अस्ति इति। इत्युक्ते आत्मनः नित्यैक स्वभावस्य अव्यभिचारात् आत्मनः आत्मा एकः नित्यः एतस्मिन् व्यभिचारः अस्ति, परिवर्तनम् अस्ति। जाग्रतौ यदि पृथक् कश्चन आत्मा, सुषुप्तौ स्वप्ने यदि पृथक् कश्चन आत्मा, सुषुप्तौ यदि पृथक् कश्चन आत्मा, तर्हि आत्मनः तत्र पृथक्ता इत्युक्ते व्यभिचारता अस्ति। व्यभिचारः इत्युक्ते अन्यत्र गमनम्।
एवं चेत सर्वेषां विषयाणाम् अहमेव बोद्धा ज्ञाता इति न भवेत्, अन्यथा किं भविष्यति? इदानीं फाइल कुत्र अस्ति इति कः द्रष्टव्यः? रजिस्ट्रार समीपं गच्छति, रजिस्ट्रार वदति क्लर्क द्रष्टव्यः, क्लर्क वदति अहम् इतः प्रेषितवान्, अग्रे द्रष्टव्यः। टेबल द्वितीयं तृतीयं चतुर्थं पृथक् पृथक् अस्ति। अत्र एवमेव जाग्रत अवस्थायां किं दृष्टम् इति अस्माकं कृते पृथक् टेबल किमपि द्रष्टव्यमस्ति। प्रष्टव्यः जाग्रत अवस्थायां किं दृष्टं भो, इदानीं कलेक्ट् करणीयमस्ति सर्वं। स्वप्ने किं दृष्टं वदतु, इदानीं किमस्ति सर्वं कलेक्ट् कृत्वा रिपोर्ट् दातव्यमस्ति। एवं नास्ति खलु? अहमेव जाग्रत अवस्थायाम्, अतः अहं मम स्वरूपभेदः तत्र नासीत्। न चेत् जाग्रत अवस्थायाम् एकः आत्मा उत्पद्यते, जाग्रत व्यवहारः समाप्तः, सः आत्मा अपि जाग्रत विषये सह गतः। अनन्तरं स्वप्नावस्थायाम् अन्यः आत्मा उत्पन्नः, सः कः? स्वप्नस्य आत्मा। अनन्तरं स्वप्नविषयान् सर्वं लिखित्वा गतः। पुनः सुषुप्त्यवस्थायाम् अन्यः एकः, सः सुषुप्त व्यवहारं सर्वं लिखित्वा गतः। अनन्तरं चतुर्थः अहं किं करिष्यामि? सर्वेषां कलेक्शन् कृत्वा ओ एवमिति वदिष्यामि। एवं नास्ति खलु? अतः आत्मनः व्यभिचारता नास्ति। तस्मात् आत्मनः नित्यैक स्वभावस्य अव्यभिचारात्। व्यभिचारः चेत् शोकत्वानुपपत्तिः। यदि जाग्रत व्यवहारस्य आत्मा भिन्नः अस्ति तर्हि जाग्रत व्यवहारस्य प्रभावः आत्मनि। यदि स्वप्नकालस्य आत्मा भिन्नः अस्ति, स्वप्नकालस्य प्रभावः आत्मनि। परन्तु अत्र तु व्यभिचारः आत्मनि नास्ति, तस्मात् भिन्नम् अस्ति। अतः जाग्रत अवस्थायां यत्किमपि अस्ति तन्न मम। अन्यथा स्वप्नावस्थायां जाग्रत अवस्थायां द्वयोः भेदः अस्ति। मया यथा उक्तं, कस्मैचित् 1,00,00,000 रूप्यकाणि दत्तानि, सः उक्तवान् अहं सप्ताहानन्तरं दास्यामि। इदानीम् एतत् कदा दत्तं? स्वप्ने। जाग्रत अवस्थायां प्राप्स्यति, सः दास्यति वा? कश्चित् जाग्रत अवस्थायां बहूनि रूप्यकाणि दत्तवान्, स्वप्नावस्थायां सः उक्तवान् इदानीं प्रत्यर्पणस्य आवश्यकता नास्ति, सः अङ्गीकरिष्यति? नास्ति, वयस्यपि व्यवहारस्य। अतः एवं शोक कारणत्वानुपपत्तेः। यदि अहम् इन्द्रियादीनि न अस्मि तर्हि इन्द्रियाणां ये धर्माः शोकादि धर्माः सन्ति, ते धर्माः अपि मनसः विषयः यः अस्ति सः विषयः अपि मम न वर्तते इति अनुपपत्तिः न प्राप्यते इति। तथा च श्रुत्यन्तरम् अन्या श्रुतिः अपि अस्ति, तरति शोकम् आत्मवित्, अर्थात् एवं ज्ञात्वा आत्मवित् शोकं तरति, ज्ञात्वा ज्ञानानन्तरम् इति। क्षमा। एकवारं मन्त्रोच्चारणं कुर्मः। इन्द्रियाणां पृथक् भावम् इन्द्रियाणां पृथग्भावम् उदयास्तमयौ च यत् उदयास्तमयौ च यत् पृथगुत्पद्यमानानां पृथगुत्पद्यमानानां मत्वा धीरो न शोचते। मत्वा न शोचति। इतः परं मन्त्रद्वयम् एकमेव विषयं सूचयति। प्रायः एतस्मिन् विषये पूर्वमपि आगतम् अस्ति, अतः तद्वयम् अनन्तरं मिलित्वा वयं द्रक्ष्यामः। केवलम् एकवारम् उच्चारणं कुर्मः। इन्द्रियेभ्यः परं मनो इन्द्रियेभ्यः परं मनो
मनसः सत्त्वमुत्तमम् मनसा सत्त्वमुत्तमम् सत्त्वादधिमहानात्मा सत्त्वादधिमहानात्मा महतो व्यक्तमुत्तमम् महतो व्यक्तमुत्तमम् अव्यक्तात्तु परः पुरुषो अव्यक्तात् परः पुरुषो व्यापको लिंग एव च व्यापको लिंग एव यं ज्ञात्वा मुच्यते जन्तुः यं ज्ञात्वा मुच्यते जन्तुः अमृतत्वं च गच्छति अमृतत्वं गच्छति। अनंतर कालांश वक्ष्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ।